श्री निबंध संग्रहाख्य व्याख्या समुल्लसिता सुश्रुत संहिता सूत्रस्थानं प्रथमोऽध्यायः। सहस्राक्षं गणाधीशं स्वगुरुं च सरस्वतीं जनकं जनयित्रीं च शास्त्रादौ प्रणमाम्यहम्। समस्तजनपदतीलकल्पके श्रीभादानकभेषे नगरी वरमथुरारासमीपे अंकोला नामक वैद्यस्थानमस्ति, यत्र सौरवंशजा ब्राह्मणाः समस्तभूमिपतिं मान्या अश्विनीकुमारसमानाः प्रावर्णचन्द्ररुचि यशः प्रसादितदिग्मण्डला वेद्या अभूवन्। तदन्वये गोविन्दनामा चिकित्सक शिरोमणिरभूत्। ततस्तत्पुत्रो भीषक्शिरोमुकुटमणि जयपालः समजनी। तत्नयश्च समस्तशास्त्रार्थतत्त्वज्ञो भरतपालः सञ्जातः। तत्पुत्रः स्वकुलनभस्थलचन्द्रमा विवेकबृहस्पतिः श्रीसहपालदेवनृपतिवल्लभः श्रीडल्हणः सम्मभूत्। तेन श्रीजिज्जटं टीकाकारं श्रीगयदासभास्करो च पञ्जिकाकारो श्रीमाधवब्रह्मदेवादीन् टिप्पणकाराश्चोपजीव्य आयुर्वेदशास्त्र शुश्रुतव्याख्यानाय निबन्धसंग्रहः क्रियते। यद्यपि सुश्रुतोपरि जिज्जटादीष्टिका रचिताः, तथापि तासां कुशाग्र्यम् अधीयाम अभिगम्य त्वादल्पवेध सामनुग्रहाय सुश्रुतं व्याख्यातुकामस्य मम प्रयासः सफलः। अथातो भेदोत्पत्तिम् अध्यायं व्याख्यास्यामः। यथोवाच भगवान् धन्वन्तरिः। अथातो भेदोत्पत्तिम् अध्यायं व्याख्यास्याम इति। ननु कथमत सूत्रमिदं चतुर्विधानि हि सूत्राणि भवन्ति हि। तद्यथा प्रतिसंस्कर्तृसूत्रम् एकीयसूत्रं शिष्यसूत्रं गुरुसूत्रं चेति। यः प्रतिसंस्कृतसूत्रं नास्त्येवेत्येके अन्ये त्वस्तीति भाष्यन्ते। यथा च तदस्ति तथैव नैकट्येन कथयिष्यामः। एकीयसूत्रं यथा तत्र लोहितकपिलपाण्डुपीतनीलशुक्लेष्वप्रदेशेषु मधुराम्ललवणकटुतिक्तकषायाणि यथा संख्यमुदकानि भवन्तीत्येके भाषन्ते। सुश्रुत अध्याये पञ्चचतुर्दशे इति हि शिष्यसूत्रं। यथा वायोः प्रकृतिभूतस्य व्यापन्नस्य च लक्षणं स्थानं कर्म च रोगाश्च वदस्व वदताम्बर। निदान अध्याय प्रथमोऽध्यायः इति हि गुरुसूत्रं। यथा देहे विचरतस्तस्य लक्षणानि निबोध मे। निदान अध्याय प्रथमो इति। एवं सूत्राणाम् अनेकत्वात् कस्येदं सूत्रम् इच्यते। गुरोरवैवतः सूत्रम् शिष्येण ग्रन्थं चिकीर्षता लिखितम्। अन्ये तु शिष्यस्येवेदं सूत्रमित्याहुः। स त्वात्मशिष्येषु धन्वन्तरी प्रशिष्येषु प्रतिज्ञां कृतवान्। तन्नेच्छति गै किमेतत् स्वकपोलकल्पितं सुश्रुतेनोक्तम् अथवा यथैव गुरुणोदीरितमिति पृष्टः। प्रतिसंस्कर्ता सुश्रुतं मुखेनेदमाह। यथोवाच भगवान् धन्वन्तरिरिति। इदं प्रतिसंस्कर्तुं सूत्रं यत्र यत्र परोक्षे लिट् प्रयोगस्तत्र तत्रैव प्रतिसंस्कृतु सूत्रं ज्ञातव्यमिति हि। प्रतिसंस्कर्तापीह नागार्जुन एव अथ शब्दो अनन्तरार्थ एव। अतो युष्मच्छल्यदन्तोपदेशका मिताद् अनन्तरं वेदोत्पत्तिमिति अस्यादौ आयुः शब्दो लुप्तो ज्ञेयः। तेन आयुर्वेदोत्पत्तिमिति उत्पत्तित्राभिव्यक्तिः न त्वभूतप्रादुर्भावः अधीयन्ते अस्मिन् अर्थः इत्यध्यायः व्याख्यास्याम इति। विशेषे आङ् अभिव्याप्तो व्याख्यास्यामः पृथक्ष्यामः। अन्ये तु अथ शब्दः शिष्यप्रश्नान्तर्ये अतः शब्दो हित्वर्थः यत् एते शिष्याः प्रजाहितार्थम् आयुर्वेदं
गुरुं प्रपच्छुः। अतो हेतोरित्यर्थः। अपरे तु विविधप्रकारे अभिमुख्ये शेषं समम् एतेनातः शल्यतन्त्रोपदेशकामिताद् अनन्तरम् आयुर्वेदाभिव्यक्तिः अधिकृत्य कृतो योऽध्यायस्तं विशेषाभिव्याप्ता प्रकथयिष्यामः। द्वितीयव्याख्यानपक्षेऽपित्थं योजनीयं यथोवाचेति व्याद्रगुप्तवान् भगवान् धन्वन्तरीति समस्तैश्वर्यमाहात्म्य च श्रीकामार्थप्रयत्ने युक्तो भगवान् इत्युच्यते। अन्ये तु ज्ञानातिशयवान् पुरुषातिशयो भगवानः। अपरे तु अष्टगुणैश्वर्यवाने वात्र भगवान् अथात इत्यादिकं प्रतिज्ञासूत्रम् अद्यप्यध्यादो लिखितं। तथापि वत्स सुश्रुत अध्याय प्रथम सुश्रुत सूत्र 14 इति अनन्तरं द्रष्टव्यम्। अन्ये तु अध्याप्याश्च भवन्तो वत्साः सुश्रुत अध्याय प्रथमो सूत्रं पंचमो इत्यनन्तरं पठन्ति तन्नेच्छति गै। अत्र केचित् वेदोत्पत्तिं नामाध्यायम् इति पठन्ति। अथ खलु भगवन्तम् अमरवर ऋषिगणपरिवृत्तमाथ हस्तं काशीराजं दिवोदासं धन्वन्तरीमोपधेन भवैवर्ण उपभ्र पौष्कल करवीर्य गोपुरक्षित सुश्रुत प्रभूतय ऊचुः। अथ खल्वित्यादि अथेति मंगलार्थः तत्तु श्रोतु व्याख्यातो क्रियाफलसिद्धिं कथयति खलु वाक्यशोभार्थः। अन्ये तु निश्चयार्थः परमवर देवश्रेष्ठं पूर्वजन्ममन्यमृतोद्धरणात्। अन्ये तु ब्रह्मणोऽवतरणात्वात् ऋषिगणपरिवृतं देवर्षि ब्रह्मर्षि राजर्षि समूहे विष्टितं तपोज्ञानबाहुल्याद् उपादेयवाक्यत्वाच्च आश्रमस्थं वानप्रस्थाश्रमस्थं एतेन राज्यचिन्तापरित्यागाद् आनुकूलचित्तत्वं राजर्षित्वं च सूचितं। काशीराजं वाराणसी जनपदं नृपतिं काशीराजस्य निर्वाणपदाभिलाषित्वात् तत् पुत्रत्वम् आपन्नमिति काशीराजं काशीराजानाम् एकत्वाद् विशेषेण माह दिवोदासं दिवीति शब्देन अत्र ततस्था देवाः कथ्यते ते पूजाकाम्यया सम्प्रदीयते यस्मै स दिवोदासस्त्वम्। अन्ये तु दासशतीकर्माणि यत्नेन करोतीति दासः दीवः स्वर्गस्य दासो दिवोदासत्वं सर्वजनप्रसिद्धं विशेषेण माहं धन्वन्तरीरीति धनुश्शल्यशास्त्रं तन्य अन्यं पारम ईयर्ति गच्छतीति धन्वन्तरिः तम् अपरा व्युत्पत्ति विस्तरभयान्न लिखिता औपधेनववादयः सुश्रुतान्ता सप्तशिष्या ऊचुः उक्तवन्तः प्रभृति शब्देन भोजादयः। अन्ये तु गोपुररक्षितो इति नामद्वयं मन्यन्ते इत्यौपधेनवादयोष्टौ प्रभृति ग्रहणानिमित्कायनं गार्ग्य गालवाः। एवम् एतान् 12 शिष्यानाहुः। ननु प्रश्नकर्तृतया सुश्रुतस्य मुख्यत्वादावस्य नामग्रहणमुचितं स्यात्। कथम औपधेनवादिनामान्यत् अनुवक्तानि सत्यं देवर्षयस्ते राजर्षिणां पूज्या इति न दोषः। भगवन् शारीरमानस आगन्तु अभिव्याधिभिः विविध वेदनाभिघातोपद्रुतान् सनाथानप्यनाथवाद्विचेष्टमानान् विक्रोशतश्च मानवानभिसम्मिक्ष्य मनसि न पीडा भवति तेषां सुखेषिणां रोगोपशमनार्थम् आत्मनश्च प्राणायात्यार्थ प्रजाहित हेतो आयुर्वेदं श्रोतुमिच्छाम इहोपदिश्यमानम् अत्रायत्तमेहिक आमुष्मिकं च श्रेयः तद्भगवन्तम् उपपन्नाः स्मः शिष्यत्वेनेति। ऋष्यस्ते तं काशीराजं प्रति किमुचूरित्याह भगवन्नित्यादि भगवन्निति
संबोधने तत्र शारीरा वातादि वैषम्यनिमित्ता मानसा रजस्तमसंभूता कामादयः आगन्तवो व्याघ्रादिकृता शस्त्रादिकृताश्च स्वाभाविकानां त्रा ग्रहणम् अस्मिच्छास्त्रे तत्प्रतिकारस्य प्राधान्यसूचनार्थम् अथवा आत्मनश्च प्राणयात्रार्थ इत्येवत्रेवावरोधाश्च ऋषिणां हि शारीरमानसागन्तुव्याधयः सम्भवात् केवलं स्वाभाविकव्याधिनिषेधेनैव प्राणयात्राभिप्रेता उपद्रुतान् उपसृष्टान् सनाथानपि समित्रादिकानपि अनाथवत् एकाकी जनवत् विचेष्टमानान् विरुद्धां क्रियां कुर्वाणान् एतेनायुर्वेदं विना मित्रादयोऽनर्थका इति विक्रोश तश्च विशेषादार्थस्वरे रुदतश्च न अस्माकम् आत्मनश्च प्राणयात्रार्थं प्राणानाम् अग्निशोमादीनां यात्रार्थं व्यवहारार्थं स्वस्थवृत्तानुवर्तनार्थम् अत्र केचिद् आत्मप्रजाहितहेतोः इति पठन्ति उपदिश्यमानं संक्षेपतः कथ्यमानम् अत्रायत्तमिति अत्रायुर्वेदोपदेशे आयत्तम् अधिनम् एहिफेकम् इहलोकभवम् आमुष्मिकं परलोकभवं श्रेयःकल्याणलाभः अर्थकामो मित्रादिलाभो यशश्च ऐहिकं श्रेयः स्वर्गादिविशिष्टं जन्मान्तरज्ञानादयश्च आमुष्मिकं श्रेयः अमरत्वं च तदिति हेतो यस्माद् आयुर्वेदोपदेशो द्विविधं श्रेय आयत्तं तस्माद् उपपन्नास्मः समीपमागताः स्मः शिष्यत्वेन छात्रभावेनेति। तानुवाच भगवान् स्वागतं वः सर्व एवामी मान्स्या आध्याप्याश्च भवन्तो वत्साः तेषाम् औपधेनवादीनां समीपगतानां काशिरेजन किं कृतमित्याह तानुवाच भगवानिति स्वागतं शोभनमागतं वह युष्माकम् अमीमांस्या अविचारणीया प्रसिद्धजात्यादिवत्वात् अध्याप्याश्च अध्यापनार्हाश्च वत्सा इति पक्षपातातिशयत्वसूचकं सम्बोधम् अथवा वत्साः प्रथमवयसो गवां पुत्राः वत्सा इव वत्साः अनेन विशेषेण प्रथमव्यस्त्वं पुत्रसादृश्यं दमनीयत्वं च सूचयति। इह खल्वायुर्वेदं नामोपाङ्गम् अथर्ववेदस्यानुत्पाद्येव प्रजाः श्लोकशतसहस्रमध्याय सहस्रं च कृतवान् स्वयंभू ततोऽल्पायुष्टमल्पमेधस्त्वं चालोक्य नराणां भूयोऽष्टधा प्रणीतवान्। इदानीमायुर्वेदस्य सामान्यं लक्षणं दर्शयन्नाह इह खल्वित्यादि इह खल्विति वाक्यालङ्कारे वक्ष्यमाणं वाक्यमलङ्करोति। अन्ये तु इह मयि सूत्रकारे खलु एवार्थ एतेन मय्येव आयुर्वेदोऽष्टाङ्गो नान्येषु सूत्रकारेषु अन्येषाम् एकस्येव अङ्गस्य प्रणेतृत्वात् इहेति वाक्योपक्रमे खलु संबोधने इत्यपरे उपाङ्गम् अङ्गमेवाल्पत्वादुपाङ्गं तद्यथा देहस्य बाहुजङ्गे शिर इत्यङ्गानि करचरणनासिकादीन्यु उपाङ्गानि एतेन उपाङ्गमित्युक्तम् उपाङ्गमङ्गं समीप इत्येके अनुत्पाद्यैव प्रजाः लोकसृष्टे प्राक् आयुर्वेदं प्रदर्श्य प्रजाः पुष्यान् सृष्टवान् इत्यर्थ कृतवान् संस्कृतवान् न तु पूर्वमुत्पादितवान्। कुतः नित्यत्वात् स्वयंभूः ब्रह्मा ततोऽल्पायुष्टमिति ततः प्राक्त नकरणान् अनन्तरमदम् मप्रवृत्तो सत्याम् अल्पायुष्त्वम् अल्पजीवितत्वम् अल्पमेधस्त्वं स्वल्पबुद्धित्वं भूयः पुनः अष्टधा अष्टभिः प्रकारेः तद्यथा शल्यं शालक्यं कायचिकित्सा भूतविद्या
कौमारभृत्यम् अगधतन्त्रं रसायनतन्त्रं वाजिकरणतन्त्रमिति। अथ केतेष्टो प्रकाराः इत्याह तद्यथेत्यादि शल्यमिति। शल्याहरणप्रधानं तन्त्रं शल्यतन्त्रं। शलाकायाः कर्मशालक्यं तत्प्रधानं तन्त्रमपि शालक्यं। कायोत्राग्निरुच्यते तस्य चिकित्सा कायचिकित्सा, अथवा कायो देहः तस्य चिकित्सा कायचिकित्सा। भूतानि देवासुरगन्धर्वयक्ष रक्ष पितॄनागपिशाचा अष्टो तानि वेत्यन्तानि। भूतविद्या अथवा भूताभिशापाकरणार्थ विद्या भूतविद्या। कुमाराः बालाः तेषां भृतिधारणं पोषणं च तस्या भृत्या इदं तन्त्रमिति। कौमारभृत्यम् अगदो विषप्रतिकारः तदर्थ तन्त्रम् अगधतन्त्रम्। अन्ये विषगरवैरोधी कंसप्रयोगः गदः गजस्वाभावः अगदः। अगदायत्तन्त्रमगदं तन्त्रमित्याचक्षते। रसानां रसरक्तादीनां हयनम् आप्यायनं रसायनं तदर्थं तन्त्रं रसायनतन्त्रम्। अथवा रसानां रसवीर्यविपाकादीनाम् आयुः प्रभृतिकारणानाम् अयनं विशिष्टलाभोपायो रसायनं तदर्थं तन्त्रं रसायनतन्त्रं। वाजीकरणतन्त्रमिति। येन स्त्रीषु विषये वाजीवनरः सामर्थ्यं प्राप्नोति तद्वाजीकरणं। येनात्यर्थं व्यज्यते स्त्रीषु तद्वाजीकरणम्। अन्ये तु वजनं वाजोः वेगः प्रकरणात् शुक्रस्य स विद्यते। येषां ते वाजिनः अवाजिनो वाजिनः क्रियन्ते अनेनेति वाजीकरणम्। अन्ये तु वाजिशब्देन शुक्रमभिधीयते तेन शुक्ररहितस्य वाजीशुक्रं क्रियते अनेनेति वाजीकरणं तदर्थं तन्त्रं वाजीकरणतन्त्रम् इति। शब्दोष्टाङ्गपरिसमाप्तो अथास्य प्रत्यङ्गलक्षणसमासः। अथेत्यादि अथेत्यान्तर्ये अस्य आयुर्वेदस्य प्रत्यङ्गलक्षणसमास एकमेक अङ्गं प्रति लक्षणसंक्षेपः। तत्र शल्यं नाम विविधतृणकाष्ठ पाषाणपांशु लोहलोष्टास्ति बालनखपूयास्त्रावदुष्ट व्रणान्तर्गर्भशल्योद्धरणार्थं यन्त्रशस्त्रक्षाराग्नि प्रणिधान व्रणविनिश्चयार्थं च। किं तदेकमेकमङ्गं प्रतिलक्षणं संक्षेपेणेत्याह तत्रेत्यादि। तत्र तेष्वङ्गेषु नामशब्दः प्रतिपादने शल्यं प्रतिपाद्यते कथ्यत इत्यर्थः। विविधतृणादीनां पूयास्त्रावान्तानां दुष्टव्रणस्यान्तर्मध्यादुद्धरणार्थम् उद्धरणप्रयोजनं तथा गर्भशल्यस्यापि उद्धरणार्थमित्यस्याग्रे षष्ट्या विधानेः इति केचित् पठन्ति व्याख्यानयन्ति च। अपतर्पणाद्ये रक्षाविधानान्ते द्विव्रणीयोतेरित्यर्थ। प्रणिधानार्थं निवेशनार्थं न केवलं काष्ठतृणादिशल्यं किन्तु अतिप्रवृद्धं मलदोषजं वा शरीरिणां स्थावरजङ्गमानां यत्किञ्चिदा बाधाकरं शरीरे तत् सर्वमेव प्रवदन्ति शल्यम् इति। शल्यक्यां नाम ऊर्ध्वजतृगतानां श्रवणनयनवदन घ्राणादिसंश्रितानां व्याधीनाम् उपशमनार्थम्। शालक्यमित्यादि जत्रु ग्रीवामूलम् अन्ये वक्षोसन्धिमाहु
वदनमत्र मुखकुहरमाहु घ्राणादिसंश्रितानामित्यत्र आदिशब्दात् शिरः कपालादिसंश्रितानां कायचिकित्सानां सर्वाङ्गसंश्रितानां व्याधिनां ज्वररक्तपित्तशोषोन्मादापस्मार कुष्ठमेहातिसारादीनाम् उपशमनार्थम् कायचिकित्सेत्यादि केचित् ज्वरानन्तरमतिसारं पठन्ति तन्न पञ्जीकया दूषितत्वात्। भूतविद्या नाम देवासुरगन्धर्वयक्षरक्षपितॄपिशाचनागग्रहाद्युपसृष्टचेतसां शान्तिकर्मबलिहर आदि ग्रहोपशमनार्थम्। भूतविद्येत्यादि असुरा दैत्या गन्धर्वा देवगायका यक्षा धनदादय रक्षांसि रावणप्रभृतिनि पीतरः अग्निश्वातादयः पिशाचाः पिशिताशनाः एते ग्रहाः प्रोच्यते। शान्तिकर्म बलि हरणादि ग्रहोपशमनार्थ शान्तिकर्मादिभिः अष्टग्रहोपशमनप्रयोजनम्। कौमारभृत्यं नाम कुमारभरण धात्री क्षीर दोषसंशोधनार्थम् दुष्टस्तन्य ग्रहसमुत्थानां च व्याधीनाम् उपशमनार्थम्। कौमारभृत्यादि दुष्टस्तन्यग्रहसमुत्थानां चेति दुष्टस्तन्येन दुष्टग्रहेण च जातानामित्यर्थः। तत्र दुष्टस्तन्येन शारीराः दुष्टग्रहेण आगन्तवः। अगदतन्त्रं नाम सर्पकीटलूतामुषकादिदंष्टविषव्यञ्जनार्थविविध विषसंयोगोपशमनार्थे च। अगदतन्त्रमित्यादि कीटा वृश्चिकादयः लूता मर्कटकीटभेदो वा विविधविषसंयोगोपशमनार्थमिति विविधानां नानाप्रकाराणां स्थावरजङ्गमानां विषाणां संयोगः संगमः तदुपशमाय अन्ये तु विविधविषसंयोग विषोपहतोपशमार्थं च इति पठन्ति। संयोगविषं समानमधुधृतानि। रसायनतन्त्रं नाम वयस्थापनम् आयुर्मेधाबलकरं रोगापहरणसमर्थं च। रसायनतन्त्रमित्यादि वयस्थापन वर्षशतमायुस्थापनम् आयुष्करं शताधिकमपि करोति। अन्ये तु वयस्थापनं जरापहरणं तारुण्यं बहुकालं स्थापयतीत्यर्थम्। भाजीकरणतन्त्रं नामाल्पदुष्ट क्षीणविशुष्करेतसा आप्यायनं प्रसाद उपचयन जनन निमित्तं प्रहर्षजननार्थं च। वाजीकरणं तन्त्रमित्यादि अल्परेतसः प्रकृतेव स्तोकरेतसः तेषाम् आप्यायननिमित्तं दुष्टरेतसो वातादिदुष्टरेतसः तेषां प्रसादनिमित्तं क्षीणरेतसः कारणे स्वामानम् अल्पीभूतरेतसः तेषाम् उपचयनिमित्तं विशुष्करेतसः स्वमानादत्यर्थं क्षीणरेतसः तेषां जनननिमित्तम् अथवा अल्परेतसः पञ्चविंशतिम् अप्राप्ताः क्षीणरेतसस्तु मध्यवयसः कारणात् अल्पीभूतरेतसः शुष्करेतसो वृद्धाः प्रहर्षजननार्थं चेति स्वस्थस्य शुक्रवृद्धि श्रुतिकरणार्थचित्यर्थ। एवम् अयमायुर्वेदो अष्टांग उपदिश्यते अत्र कस्मे किमुच्यतामिति। एवम् अयमिति एवम् अनेन प्रकारेण अत्रेति येषु मध्ये किमंगं शिष्यो दृश्यतां व्याख्यातमः इति शब्द सामान्येन च।
त ऊचुः अस्माकं सर्वेषामेव शल्यज्ञानं मूलं कृत्वोपदिशतो भगवानिति। स उवाचैवस्मिति। त ऊचुः ते शिष्या धन्वन्तरिं प्रति ऊचुः उक्तवन्तः शल्यज्ञानं मूलं कृत्वा शल्यज्ञानमादौ कृत्वा स धन्वन्तरिः उवाच उक्तवान् एवमस्तित्वति एवं भवत्विति। स होवाच इति केचित् पठन्ति ते हे शिष्ये सहेत्यर्थः। त ऊचु भूयोऽपि भगवन्तम् अस्माकमेकमतिनां मतमभिसमीक्ष्य सुश्रुतो भगवन्तं प्रक्ष्यति अस्मे चोपदिश्यमानं वयमप्युपधारयिष्यामः। स उवाचैवमस्वित्वमी प्रक्ष्यति पृच्छां करिष्यति।